श्रीरामचन्द्रपञ्चकं यस्मिन् सर्वमिदं विभाति विततं मिथ्येन्द्रजालादिवत् यन्नित्यं ह्युररीकृतं सुविमलं ब्रह्मादिभिर्देवतैः यन्मौलीकृतमप्यहो गुणिगणैः सच्चित्सुखात्म्यं बृहत् सोऽयं श्रीगुरुरामचन्द्र इति यो राराजते ज्ञातले जीवानां हितदर्शनाय किल यो धर्मावतारोऽभवत् सर्वत्यागपुरःसरं जनहिते यो व्यापृतो भूत्सुधा सर्वस्यात्मनि वेदने भवति यद्रूपं स्वमूर्तं शिवं सोऽयं श्रीगुरुरामचन्द्र इति यो रासजते ज्ञातले सत्यं ज्ञानमनन्तमद्यमहो यद्ब्रह्मरूपं स्फुटं माया नास्ति न चेशजीवकलना यस्मिन्न भिन्नं तथा लीला स्वीकृतविग्रहं नतजनत्राणाय चादर्शयन् सोऽयं श्रीगुरुरामचन्द्र इति यो रासजते ज्ञातले यो मूढोऽपि च मूढवत् खलु न तत्येवं श्रुतीच्छावदन् सङ्गो नास्ति तदेव राग इति वा द्वेधाजिकं यस्य नो यो विद्यावशजीविनां स्वविमलं रूपं करोति ध्रुवं सोऽयं श्रीगुरुरामचन्द्र इति यो राराजते ज्ञातले हित्वाहङ्कृतिमत्यहो पुनरिदं जीवेशबन्धादिकं मायाशक्तिविभावितं जगदिदं चाप्नोति यन्मानवः सच्चित्सौख्यमपारमद्वयपदं यद्ब्रह्म सर्वात्मकं सोऽयं श्रीगुरुरामचन्द्र इति यो राराजते ज्ञातले य इदं पठति स्तोत्रं भक्त्या श्रीराम पञ्चचकं भक्तिज्ञानविरक्त्याद्या लब्धासौ धन्यतामियात् इति श्रीरामचन्द्रपञ्चकं सम्पूर्णम्।